सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः वरवरद सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः वरवरद सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः वरवरद सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः वरवरद सर्वजनं हिवशमानाय स्वाहा। महागणपति देवता इदं नमः। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ಯಾಕೆಂದ್ರೆ ಸ್ವಾರಕ್ಕೆ ದೇವರು ತಗೊಂತಾರೆ, ಅದು ಬಿಟ್ಟು ಸಂತೆಗೆ ರಾಕ್ಷಸ ತಗೋತಾರೆ. ಓಂ ಶ್ರೀಂ ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। महागणपति देवताय नमः। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। महागणपति देवता इदं नमः। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः सर्वजनं हिवशमानाय स्वाहा। ओम श्रीं ह्रीं